ஸ்ரீ குருபியோ நமக அனைவருக்கும் நமஸ்காரம் இன்று சங்கடஹர சதுர்த்தி ஒவ்வொரு சங்கடஹர சதுர்த்தி தினத்திலும் ஓம் நமோ ஹேரம்ப மத நிவாரய என்ற சங்கடஹர சதுர்த்தி மந்திரத்தை இருபத்தோரு முறை சொல்ல நமது சங்கடங்கள் அனைத்தும் விரைவில் காணாமல் போகும் சிலரே சங்கடஹர சதுர்த்தி ரத்தம் பூஜை செய்வார்கள் அதனால் ரத்தம் இருப்போர் இல்லாதோர் பூஜை செய்வோர் அறியாதோர் அனைவருமே இந்த தினத்தில் விநாயகப் பெருமானை வணங்கி முத்கல புராணத்தில் உள்ள ஸ்ரீ கணேச பாகிய பூஜா எனும் கணேசரின் பூஜை ஸ்தோத்திரம் சொல்லி பூஜை மற்றும் பிரத பெறுவோம் இதை இந்த தினத்தில் சொல்வதால் கணேசரின் அருளால் அனைவரது வாழ்விலும் அனைத்து சங்கடங்களும் நீங்கும் நம்ம ஸ்தோத்திரத்தை பார்க்கலாம் ஸ்ரீ கணேச பாகிய பூஜா ஸ்ரீ கணேசாய நமஹ ஐ லவ் வாச்ச बाह्यपूजां वद वि भो गृत्समदप्रकीर्तितां येन मार्गेण विघ्नेशं भजिष्यसि निरन्तरं गार्ग्य उवाच आदौ च मानसीं पूजां कृत्वा घृत्समदो मुनिः बाह्यां चकारविधिवत्तां शृणुष्व सुखप्रदां हृदि ध्यात्वा गणेशान्नं परिवारादि संयुतं नासिकारन्ध्रमार्गेण तं बाह्याङ्गं चकारः आदौ वैदिकमन्त्रं स गणानां त्वेति सम्पठन् पश्चाच्च लोकसमुच्चार्य पूजयामास विघ्नपं गृत्समदौ उवाच चतुर्बाकं त्रिनेत्रं च गजास्यं रक्तवर्णकम् पाशाङ्कुशादिसंयुक्तं मायायुक्त प्रचिन्तयेत् आगच्छ ब्रह्मणां नात सुरा, सुरा सिद्धिबुद्ध्यादिसंयुक्त भक्तिग्रहणलालस कृतार्थोऽहं कृतार्तोऽहं तवागमनतः प्रभो विघ्नेशानुगृहीतोऽहं सफलो मे बभू भवत् रत्नसिंहासनं स्वामिन् गृहाण गणनायक तत्रोपविश्य विघ्नेश रक्ष भक्तान् विशेषतः सुवासिताभिरद्भिश्च पादप्रक्षालनं प्रभो शीतोष्णाम्भः करोमि ते पाद्यमुत् तोयम् सुवासितं सुवस्तुभिः आचमनं च तेनैव कुरुष्व गणनायक रत्नप्रवाणमुक्ताद्यैरणद्यै संस्कृतं प्रभो अर्घ्यं गृहाण हेरम्ब द्विरदाननतोषकम् दधि मधुघृतैर्युक्तं मधुपर्कं गजानन गृहाण भावसंयुक्तं मया दत्तं नमोऽस्तु ते पादे च मधुपर्के च स्नाने वस्त्रोपधारणे उपवीते भोजनान्ते पुनराचमनं कुरु चम्पकाद्यैर्गणाध्यक्ष वासितं तैलमुत् ङ्गं कुरु सर्वेश लम्बोदर नमोस्तु ते यक्षकर्दमकाद्यैश्च विघ्नेशभक्तवत्सल उद्वर्तनं कुरुष्व त्वं मया दत्तैर्महाप्रभो नानातीर्थजलैर्डुण्डे सुकोष्णभावरूपकैः कमण्डलोद्भवै स्नानम् कुरुडुण्डे समर्पितैः कामधीनुसमद्भूतं पयः परमपावनम् स्नानं कुरुष्व त्वं हेरम्बपरमार्तवित् पञ्चामृतानां मध्ये तु जलैः स्नानं पुनः पुनः कुरुत्वं सर्वति तेभ्यो गङ्गादिभ्यः समाहृतैः दधिधेनुपयोद्भूतं मलापहरणं परं गृहाणस्नानकार्यार्थं विनायकदयानि धेनुदुग्धोद्भवं डुण्डे घृतं सन्तोषकारकं महामलापघातार्थं तेन स्नानं कुरु सारगं संस्कृतं पूर्णं मधुमधुरसोद्भवं गृहाणस्नानकार्यार्थं विनायक नमोऽस्तु ते इक्षुदण्डसमुद्भूतां शर्करां मलनाशिनीं गृहाण त्वं तया स्नानं समाचर यक्षकर्दमकाद्यैश्च स्नानं कुरु गणेश्वर अन्त्यं मलहरं शुद्धं सर्वसौगन्ध्यकारकं ततो गन्धाक्षतादीं दूर्वाम् दूर्वां कुरान्कजानन समर्पयामि स्वल्पां त्वं गृहाण परमेश्वर ब्रह्मणस्पत्यसूक्तैश्च ह्येकविंशतिवारकैः अभिषेकं करोमि ते गृहाणद्विरदानन तत आचमनं देव सुवासितजलेन च कुरुष्व गणनातत्वं सर्वतीर्थभवेण वै वस्त्रयुग्मं गृहाणत्वम् अनर्घ्यं रक्तवर्णकम् लोकलज्जाहरं चैव विघ्ननातनमोऽस्तु ते उत्तरीयं सुचित् वै नभस्ताराङ्कितं यता गृहान् सर्वसिद्धिश मया दत्तं सुभक्तितः उपवीतं गणाध्यक्ष गृहाण च ततः परं त्रैगुण्यमयरूपं तु प्रणवग्रन्थिबन्धनम् ततः सिन्दूरकं देव गृहाणगणनायक अङ्गलेपनभावार्थं सदानन्दविवर्धनं नानाभूषणकानि त्वमङ्गेषु विविधेषु च वासुरस्वर्णरत्नैश्च निर्मितानि गृहाण भो अष्टगन्धसमायुक् गन्धं रक्तं गजानन द्वादशाङ्गेषु ते डुण्डे लेपयामि सुचित्रवत् रक्तचन्दनसं न तवा कुङ्कुमैर्युतान् अक्षतान् विघ्नराजत्वं त्वं बालमण्डले चम्पकादिसुवृक्षेभ्यः सम्भूतानि गजानन पुष्पाणि शमीमन्दर दूर्वादीनि गृहाण च दशाङ्गगुग्गुलं धूपं सर्वसौरभकारकं गृहाणत्वं मया दत्तं विनायकमहोदर नाणाजातिभवं दीपं गृहाणगणनायक अज्ञानमलजं दोषं हरन्तं ज्योतिरूपकम् चतुर्विधसम्पन्नं मधुरं लड्डुकादिकं नैवेद्यं ते मया दत्त भोजनं कुरु विघ्नप सुवासितं गृहानिदं जलं तीर्थसमाहृतं भुक्तिमध्ये च पानार्तं देवदेवेश ते नमः भोजनाति करुद्वर्तं यक्षकर्दमकेन च कुरुष्वत् गणाध्यक्ष पिबतोऽयं सुवासितं दाडिमं खर्जुरं द्राक्षां रम्भादीनि पलानि वै गृहाण देवदेवेश नाणामधुरकाणितु अष्टाङ्गदेवताम्बूलं गृहाणमुखवासनम् असकृद्विघ्नराजत्वं मया दत्तं विशेषतः दक्षिणां काञ्चना द्यान्तु नाणादातु समुद्भवां रत्नादिसंयुतां डुण्डे गृहाण सकलम् प्रिय राजोपचारकाद्यानि दानानि तु विचित्राणि मया दत्तानि विज्ञप तथाभरणन्तेहम् अर्पयामि विधानतः विविधैरुपचारैश्च तेन तुष्टो भव प्रभो ततो दूर्वाङ्कुराण्डुण्डे एकविंशतिसंख्यकान् गृहाण कार्यसिद्ध्यर्थं भक्तवात्सल्यकारणात् नानादीपसमायुक्तं नीराजनं गजानन गृहाण भाव ज्ञानादिनाशन गणानां त्वेति मन्त्रस्य जपं साहस्रकं परं गृहान गणनात तत्वं सर्वसिद्धिप्रदो भव आर्तिक्यं च सुकर्पूरं नानादिपमयं प्रभो गृहान ज्योतिषां नाथ तथा नीराजयाम्यहं पादयोस्ते तु चत्वारि नाभौ द्वे वदने प्रभो एकं तु सप्तवारं वै सर्वाङ्गेषु निरञ्जनं चतुर्वेद मन्त्रितानि गृहाणत्वं पुष्पपत्राणि विघुणप पञ्चप्रकारकैस्तोत्रैर्गाणपत्यैर्गणाधिप स्तौमित्वां तेन सन्तुष्टो भवभक्तिप्रदायक एकविंशतिसंख्यं वा त्रिसङ्ख्यं वा गजानन प्रादक्षिण्यं गृहाणत्वं ब्रह्म ब्रह्मेश भावन साष्टाङ्गा प्रणतिं न ते एकविंशतिसंमितां हे सर्वपूज्य मया कृतां न्यूनातिरिक् भावार्थं किञ्चिद् दुर्वां कुरान् प्रभो समर्पयाणि तेन त्वं साङ्गां पूजां कुरुष्वतां त्वया दत्तं स्वहस्तेन निर्मल्यं चिन्तयाम्यहं शिखायां धारयाम्येव सदा सर्वप्रदं च तद् अपराधान् सङ्ख्यातान् क्षमस्वगणनायक च मां डुण्डे तव पादप्रियं सदा त्वं माता त्वं पितामेवै सुहृत्सम्बन्धिकादयः त्वमेव गुणदेवश्च सर्वं त्वं मेन संशयः सांसर्गिकेण यत्कर्म गणेशाय समर्पये बाह्यं नानाविदं पापं महोग्रं तल्लयं व्रजेत् गणेशपादतीर्थस्य मस्तके धारणात् किल पादोदकं गणेशस्य पीतं मर्त्येन तत्क्षणात् सर्वान्तर्गतजं पापं नश्यति गणनातिगम् गणेशोच्चिष्टगन्धं वै द्वादशाङ्गेषु चर्चयेत् गणेशतुल्यरूपः स दर्शनात् सर्वपापः यदि गणेशपूजादौ गन्धभस्मादिकं चरेत् अथोच्चिष्टगन्धं तु नो चेत् तत्र विधिं चरेत् द्वादशाङ्गेषु विघ्नेशं नाम मन्त्रेण चार्चयेत् तेन सोऽपि गणेशेन समो भवति भूतले आदौ गणेश्वरं मुग्नि ललाटे विघ्ननायकं दक्षिणे कर्णमूले तु वक्रतुण्डं समर्चयेत् वामे कर्णस्य मूले वै चैकदन्तं समर्चयेत् कण्ठे लम्बोदरं देव ृति चिन्तामणि बाहौ दक्षिणके चैव हे वाम बाकुके विकटं नाभिदेशितु विघ्ननाथं समर्चयेत् कुक्षौ दक्षिण गायन्तु मयूरेशं समर्चयेत् वामकुक्षौ गजास्यं वै पृष्टे स्वानन्दवासिनं सर्वाङ्गलेपणं शस्तं चित्रितं चाष्ट कन्दकैः गणेशानां विशेषेण सर्वभद्रस्य कारणात् ततोच्छिष्टं तु नैवेद्यं गणेशस्य गुणज्म्यहम् भुक्तिमुक्तिप्रदं पूर्णं नानापानि कृन्तनं गणेशस्मरणेनैव करोमि कालखण्डनम् गाना संवासः सदास्तु मे गजानन गार्ग्य उवाच एवं गृत्समदश्चैव चकारबाह्यपूजनं त्रिकालेषु महायोगी सदा भक्तिसमन्वितः तथा कुरु महीपाल गानपत्यो भविष्यसि तथा कृत्समदस्साक्षात् तथा त्वमपि निश्चितम् इति श्रीमदान्त्ये मुद्गलपुराणे श्रीगणेशबाह्यपूजा समाप्ता श्रीगुरुभ्यो नमः அனைவரும் உத்கல புராணத்தில் உள்ள ஸ்ரீ கணேச பாக்கிய பூஜாவை இந்த தினத்தில் பாராயணம் செய்து பலன் பெறுவோம் நல்லதை நடக்கும் நமஸ்காரம்